परात् परतरं ब्रह्मा तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाधर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयुतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्ययमीश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन क्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु।